व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदै रंशविप्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशा। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। साम्प्रतम् अनुदात्तगीत आत्मनेपदम् इति सूत्रस्य विचारः प्रचलति। अद्य व्याख्यानप्रसंगे पूर्वदिने तत्तर्हि प्रत्ययनियमे द्वितीयं शेषग्रहणं कर्तव्यम् इति प्रश्ने भाष्यकारः कथयति न कर्तव्यम्, अत्र योगविभागः करिष्यते। अनुदात्तगीत आत्मनेपदं भावकर्मणोः ततः कर्तरि, कर्तरि च आत्मनेपदं भवति भावकर्मणोः ततः कर्मव्यतिहारे कर्तरित्येव भावकर्मणोः इति निवृत्तम्। एवं रूपेण व्याख्यानं जातम्। तत्र भाष्यकारः आक्षिप्तवान् यथैव तर्हि कर्मणि कर्तरि भवति एवं भावेपि कर्तरि प्राप्नोति। एवं रूपेण यदा योगविभागः क्रियते तर्हि एति जीवन्तम् आनन्दः नास्य किञ्चित् रुजति इत्यादि स्थलेपि तत्र भवितुमर्हति। अत्र नास्य किञ्चित् रुजति इत्यत्र पीडारूपं भावः स्वभावं तत्र वस्तु भवति। यदि तर्हि कर्मणि कर्तरि आत्मनेपदं भवति तत्र अत्र हन्यमानः हन्ति एवं रूपेण अत्र प्रयोगः भवितुमर्हति। चेदुच्यते अत्र तथा दोषः नास्ति, प्रत्यासत्या एक धातु विषयकं कर्मकर्तृत्वम् अत्र स्वीक्रियते। यस्य स्वाश्रयं कर्तृत्वं वर्तते कर्मशास्त्रातिदेशात् औपचारिकं कर्मत्वं तत्रैव भवति, अन्यत्र न भवति। एवं रीत्या क्रियते चेत् तर्हि दोषः नास्ति। इत्थं कश्चन विचारितवान् आक्षेप विषये। तदा भाष्यकारः एतस्य समाधानविषये पृथक्तया द्वितीयं योगविभागं प्रस्तौति। द्वितीयः योगविभागः करिष्यते। अत्र योगविभागविषये अत्र सूत्रत्रयं गृह्यते। अनुदात्तगीत आत्मनेपदं भावकर्मणोः कर्तरि कर्मव्यतिहारे। एतानि सूत्राणि आदाय एव अत्र योगविभागः क्रियते। प्रथमः योगः तु तत्सूत्रं सर्वं भवति अनुदात्तगीत आत्मनेपदं यथा वर्तते तथैव। अत्र भावकर्मणोः इत्यत्र भाव इति पृथक् पदं, कर्म इति पृथक् पदं। भावकर्मणोः इति सप्तम्यन्तत्वात् अत्र भावे इति एकः योगः, कर्मणि इति च द्वितीयः योगः। एवं कर्तरि कर्मव्यतिहारे इत्यस्मात् कर्तरि इति पृथक्कृत्य कर्तरि इति तत्र योगविभागः पृथक्तया स्वीक्रियते। अन्यः योगः भवति कर्मव्यतिहारे। एवं अनुदात्तगीत आत्मनेपदम् इति एकः योगः, भावे इति द्वितीयः, कर्मणि इति तृतीयः, कर्तरि इति चतुर्थः, कर्मव्यतिहारे इति पंचमः। एवं पंचयोग विभागाः एतस्य भवन्ति।
अर्थः कथं स्यात् एतेषां योगविभागानां तत्र अनुदात्ततात्म्यपदम् अनुदात्तेत्यः धातुः ङेतियः धातुः ततः आत्मनेपदस्य नियमनं भवति इति प्रथमस्य अत्र भावे यत्र लकारः तत्र आत्मनेपदं भवति एवं कर्मणि यत्र लकारः तत्रापि आत्मनेपदं भवति एवं रूपेण अत्र विचारः सञ्जातः। कर्तरि योग विभागस्य कर्तरि आत्मनेपदं भवति इति भवति। अत्र कर्मणि इत्यनुवर्तते कर्तरि योग विभागे तो कर्तरि कर्मणि च आत्मनेपदं भवति। भावे इति योगस्य अत्र निवृत्ति भवति कर्तरि इत्यत्र। कर्मव्यतिहारे इत्यत्र केवलं कर्तरि इत्यस्यैव सम्बन्धः भवति कर्मणि इत्यस्य सम्बन्धः न भवति। अतः कर्मव्यतिहारे कर्तरि एव आत्मनेपदं भवति एवं रूपेण एते नियमाः एतेषां योगानां भवन्ति अत्र एव स्वीक्रियते। अत्रापि तत्र एकः क्षेपः भवति भवतूनाम् एते पञ्च योग विभागाः भवन्ति सूत्रीणि सूत्राणि आदाय एतत् सर्वं स्वीकारेपि अत्र शेषात् कर्तरि परस्मैपदम् इति सूत्रे शेषग्रहणं करणीयमेव। तत्र शेष इति पदस्य तत्र प्रत्याख्यानं न भवितुमर्हति तस्य आवश्यकत्वात् एवं शेषग्रहणं कर्तव्यम्। किमर्थं शेषग्रहणं करणीयम् उच्यते अनुपराभ्यां क्रिया इत्येवमर्थम्। अत्र शेषात् कर्तरि परस्मैपदम् इति सूत्रं कर्तरि आत्मनेपदनिमित्तानात् धातोः कर्तरि यः लकारः तत्र परस्मैपदस्य नियमनं भवति। एवमेव तत्र अनुपराभ्यां क्रिया इति सूत्रं वर्तते। अनुपराभ्यां क्रिया इति यत् सूत्रं तत् आत्मनेपदं विदधाति। तत्र एवं कथयामि तत्र तो अनुपराभ्यां क्रिया इति यत् सूत्रं वर्तते तत् सूत्रम् अत्र किं करोति अत्र परस्मैपदं विदधाति। कर्तृभिप्राय क्रियाफले गन्धनादिषु अर्थेषु तत्र यत् आत्मनेपदं विहितं भवति गन्धनाक्षेपण इत्यादि सूत्रेण तं प्रवाद्य आत्मनेपदं विदधाति एतत् सूत्रम्। तेन अनुकरोति पराकरोति एवं भूतानां प्रयोगाणाम् अत्र सिद्धिः जायते। अत्र शेषात् इति इत्यस्य तत्र अत्र स्वीकारः कथं भवति अनुपराभ्यां क्रिया इति सूत्रानुरोधात्। अतएव भाष्यकारः वदति एवमपि शेषग्रहणं कर्तव्यम् अनुपराभ्यां क्रिया इत्येवमर्थम्। यत्र कर्तरि अनुपूर्वकात् परापूर्वकात् क्रिया धातोः लकारः भवति तर्हि तस्मिन् स्थाने परस्मैपदस्य नियमनं भवति आत्मनेपदस्य नियमनं न भवति एवं क्रियते। तेन अत्र यदा कर्म कर्तरि स्थितिः जायते तत्र एतस्य सूत्रस्य प्रवृत्तिः न भवेत्। यथा अनुक्रियते स्वयमेव पराक्रियते स्वयमेव अत्र कर्मकर्तव्यस्थले फलतः अत्र शेषात् इति ग्रहणं करणीयं भवति। यतो हि अत्र कर्मकर्तरि प्रयोगे सति अत्र आत्मनेपदस्य नियमनं जायते। तत्र कारणमित्थमस्ति यत्र आत्मनेपदस्य यदा नियमनं जायते तदा अत्र
आत्मनेपदस्यैव अत्र स्वरूपं भवति इत्थं तत्र विधायकं सूत्रं यद् वर्तते तच्च सूत्रमत्र तच्च सूत्रम् अत्र आत्मनेपदस्यैव नियमनं विदधाति। तत्र आत्मनेपद नियामकं सूत्रं भवति। अत्र अत्र कर्मवत् कर्मणा तुल्य क्रिया इति सूत्रेण अत्र कर्मवत् भावात् अत्र आत्मनेपदस्य स्वरूपं जायते, अर्थात् आत्मनेपदस्य नियमनं भवति। अतएव अनुक्रियते पराक्रियते स्वयमेव इत्यादि स्थलेषु आत्मनेपदं भवति, परस्मैपदं न भवति। तत्र नियमनस्य तत्सादृशत्वात् अत्र कार्यातिदेशः कर्मवत्कर्मणा तुल्यक्रिया इति सूत्रेण जायते। अत्र प्रश्नः भवति यत् अनुपराभ्यां क्रियाः यः योगः वर्तते सः साक्षात् कर्मव्यतिहारी इति योगात् परः नास्ति। मध्ये शेषात् कर्तरि परस्मैपदम् इति सूत्रं वर्तते। फलतः शेषात् कर्तरि परस्मैपदम् इत्यस्य बाधः कर्मव्यतिहार विषये यद्यपि भवति तथापि अनुपराभ्यां क्रिया इत्यस्य बाधः न भवति योग विभागे। कथं न भवति एतस्मिन् विषये तत्र भाष्यकारः प्रतिपादयन्ति। अतएव प्रश्नः भवति ननु चैतदपि योग विभागादेव सिद्धम्, एतदपि योग विभागादेव सिद्धं स्यात्। यतो हि प्राप्तिमात्रं योग विभागेन बाध्यते, उच्यते न सिद्ध्यति। अनन्तरा या प्राप्ति सा योग विभागेन शक्या बाध्यते। अनन्तरा अव्यवहित परस्य या प्राप्तिर्वर्तते तस्यैव बाधकः अयं योग विभागः भवितुमर्हेत्। किन्तु या प्राप्ति व्यवहिता वर्तते तस्य बाधकः अयं योगः न भवितुमर्हति। कथम्? अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा। तत्र विधिः प्रतिषेधो वा अनन्तरस्य अर्थात् अव्यवहित परस्यैव बाधकं भवति, सर्वस्य बाधकं न भवति इति तात्पर्यं तस्य वर्तते। उत तत्र परा प्राप्तिः अप्रतिषिद्धा, परा प्राप्तिः अबाधितया अप्रतिषिद्धा अर्थात् तस्य प्रतिषेधः न भवति, तो तया प्राप्नोति, तया प्राप्त्या अत्र भवितुमर्हति। प्रश्नः भवति ननु चेयं प्राप्तिः परां प्राप्तिं बाधते। कथं परां प्राप्तिं बाधेत? तत्पूर्वविप्रतिषेधेन। यथा परविप्रतिषेधः भवति तथैव पूर्वविप्रतिषेधोपभवति। अत्र पूर्वविप्रतिषेधः कथं भवितुमर्हेत्? तस्य कारणमत्र सूत्रद्वयं। शेषात् कर्तरि परस्मैपदम् इति सूत्रम्, अनुपराभ्यां क्रिया इति सूत्रम्। अत्र शेषात् कर्तरि परस्मैपदम् इति सूत्रस्य अवकाशः भवति याति वाति इत्यादि स्थलेषु शेषात् कर्तरि परस्मैपदम् इति सूत्रं चरितार्थं भवति। अनुपराभ्यां क्रिया इति सूत्रं यत्र अशेषः कर्तृप्राय क्रियाफल विषयः भवति, अनुकरोति पराकरोति इत्यादि स्थलविषये तत्र एतत् सूत्रं चरितार्थं भवति। फलतः कर्मकर्तरि उभय प्रसंगे अत्र पूर्वप्रतिषेधेन
शेषात् कर्तरि परस्मैपदम् इत्यस्य प्राप्तिर्भवति सापि योग विभागेन बाध्यते। एवं रूपेण अत्र ननु चेयं प्राप्तिः परां प्राप्तिं बाधते इत्यस्य एतत् तात्पर्यं वर्तते यत् कैयटः तत् तात्पर्यम् अत्र प्रकटितवान्। भाष्यकारः एतस्य समाधानं विषये कथयति नोत्सहते प्रतिषिद्धा सती बाधितुम्, अर्थात शेषात् कर्तरि परस्मैपदम् इति सूत्रम् स्वयमेव योग विभागेन तत्र बाधितं वर्तते। फलतः यह स्वयमेव पूर्व योगेन बाधितः सः अन्यस्य बाधकं न भवितुमर्हति। फलतः शेषात् कर्तरि परस्मै इति सूत्रम् अनुपराभ्यां क्रिया इत्यस्य बाधकं न भवितुमर्हति इति व्याख्यातवान् भाष्यकारः नोत्सहते प्रतिषिद्धा सती बाधितुम् इत्यनेन। एतस्य तात्पर्यं सम्यक्तया कैयटः प्रतिपादयति। शेषादि प्राप्तिर्योग विभागेन अपवादेन कर्म कृति विषयाद् विषयान्तरं नीता नोत्सहते परां प्राप्तिं बाधितुम् इत्यर्थः। अथवा इयं योग विभाग प्राप्तिः अविशेषात् अनुपरभ्यां क्रियाम् इत्येतामपि प्राप्तिं बाधिष्यते। नोत्सहते अपवादापवादत्वानुपराभ्याम इत्येतया प्राप्त्या प्रतिषिद्धा नोत्सहते तामेव बाधितुम्। यतोहि अनुपराभ्यां क्रिया इति सूत्रं तत्र शेषात् कर्तरि परस्मैपदम् इत्यस्य अनन्तरं पठितं वर्तते। गणनावक्षेपण इत्यादि सूत्रेण यत् आत्मनेपदस्य प्राप्तिर्भवति तस्य बाधकं भवति एतत् सूत्रं। तत्र यद्यपि तत्र शेषात् कर्तरि तस्य प्रवृत्तिर्नास्ति, फलतः अत्र तस्य अपवादापवादत्वानुपरभ्याम् इत्येतया प्राप्त्या अर्थात् शेषात् कर्तरि इत्यस्य अत्र अविषया भवति गन्धनावक्षेपण इत्यादि सूत्रम्। तेन अत्र आत्मनेपदस्य प्राप्तिर्भवति, किन्तु अपवादस्य अपवादा भवति अनुपराभ्यां क्रिया। तो अबाधा इसलिए कैयटः कथयति अबाधापवादत्वात् अनुपराभ्याम् इत्येतया प्राप्त्या प्रतिषिद्धा नोत्सहते तामेव बाधितुम्, अर्थात् अनुपराभ्यां क्रिया इत्यस्य बाधकं तत्र न भवितुमर्हति पूर्वनिषेधेनापि शेषात् कर्तरि परस्मैपदम् इति सूत्रम्। एवं अत्र विचारं प्रकटितवान् भाष्यकारः इति सर्वमपि विषयं कोडीकृत्य समादधाति। एवं तर्हि कर्तरि कर्म व्यतिहार इत्यत्र कर्तृग्रहणं प्रत्याख्यायते। अर्थात कर्तरि कर्म व्यतिहारी सूत्रे कर्तरि इत्यस्य आवश्यकता नास्ति, तस्य प्रत्याख्यानं क्रियते। तत् प्रकृतम् उत्तरत्र अनुवर्तिष्यते, किन्तु तत्र पठितम् अर्थात कर्तरि कर्म व्यतिहारे इति सूत्रे कर्तरि इति पदस्य तत्र तस्य कर्तरि इत्यर्थस्य ग्रहणाय तत्र आवश्यकता नास्ति, किन्तु तत्र यत् पठितं कर्तरि इति पदं तस्य अनुवृत्तिर्भवति अत्र शेषात् कर्तरि परस्मैपदम् इति सूत्रे। अतएव अत्र भाष्यकारः कथयति कर्तरि कर्म व्यतिहार इत्यत्र कर्तृग्रहणं प्रत्याख्यायते। तत्प्रकृतम् उत्तरत्र अनुवर्तिष्यते। तत्प्रकृतम् अर्थात कर्तरि व्यतिहार सूत्रे पठितं यत् कर्तरि पदं तत्प्रकृतम् उत्तरत्र अर्थात शेषात् कर्तरि परस्मैपदम् इत्यत्र अनुवर्तिष्यते। तत्र अनुवर्तनं भवति। सूत्रस्वरूपं किं स्यात्? शेषात् कर्तरि कर्तरि परस्मैपदम् इति सूत्रस्वरूपं स्यात् कर्तरि इत्यस्य अनुवृत्तौ सत्याम्। तत्र प्रश्नः भवति यदा एकं कर्तरि इति पदं तत्र वर्तते पुनः कर्तरि इति अन्यस्य पदस्य अनुवर्तनस्य का आवश्यकता उच्यते। अतएव कथयति किमर्थम् इदं कर्तरि कर्तरि इति अर्थात कर्तरि कर्तरि पदद्वयस्य अत्र उपस्थानस्य का आवश्यकता वर्तते, किं प्रयोजनमस्ति उच्यते। कर्तैव यः कर्ता तत्र यथा स्यात् कर्ता चान्यश्च यः कर्ता तत्र मा भूत्। अर्थात
कर्तैव यः कर्ता कर्तृरूपः यः कर्ता वर्तते तत्रैव परस्मैपदं भवति। यत्र कर्तापि वर्तते कर्म अपि वर्तते एवं स्थिति यस्य वर्तते तत्र शेषात् कर्तरि परस्मैपदे इति सूत्रस्य प्रवृत्तिर्न भवति। कर्ता चान्यस्य यः कर्ता तत्र मा भूत् एवं रीत्या अत्र विचारः जातः। ततः अनुपरभ्यां क्रिया कर्तरि कर्तरि इत्येव एवमेव अनुपरभ्यां क्रिया इत्यस्य सूत्रस्यापि स्वरूपं वर्तते। यत्रैव कर्तैव कर्ता वर्तते तत्रैव अनुपूर्वकात् परापूर्वकात् क्रियधातोः परस्मैपदं भवति। यत्र कर्तापि भवति कर्मपि भवति तत्र एतत् सूत्रं न प्रवर्तते। फलतः अनुक्रियते स्वयमेव पराक्रियते स्वयमेव इत्यादिषु कर्म कर्तरि विषयेषु अत्र अनुपरभ्यां क्रिया इति सूत्रस्य प्राप्तिरेव न भवति। इत्थं समाधानं भगवता भाष्यकारेण दत्तम्। अन्यत् सूत्रम् अग्रे वर्तते कर्तरि कर्म व्यतिहारे भाष्ये। यद्यपि एतस्य अनन्तरं सूत्रं भावकर्मणो इति वर्तते। भावे कर्मणि च लकारे तत्र तस्य लस्य स्थाने तत्र आत्मनेपदस्य नियमनं भवति। किन्तु अत्र भावकर्मणो इति सूत्रे भाष्यं नास्ति। एतस्य व्याख्यानं यद्यपि काशिकायां सम्यक्तया विहितं वर्तते। लः कर्मणि च भावे चाक्रमिकेभ्यः इति भावकर्मणोः विहितस्य लस्य तिवादयः सामान्येन वक्ष्यन्ते तत्रेदमुच्यते भावे कर्मणि च आत्मनेपदं भवति। भावे गिलायते भवता सुप्यते भवता आस्यते भवता कर्मणि क्रियते घटः ह्रियते भारः कर्म कर्तरि लूयते केदारः स्वयमेव परस्मैपदं न भवति। एवं रूपेण तत्र व्याख्यानं जायते। अत्रैव भगवता अत्र काशिकाकारेण अत्र कर्तृग्रहणं तस्य विचार्य एव तस्य विधाने द्वितीयं कर्तृग्रहणम् अनुवर्तेन कर्तैव यः कर्ता तत्र परस्मैपदं स्यात्। इत्थमेव व्याख्यानं भाष्यानुसारं काशिकाकारेण अत्र विहितम्। एतत् सूत्रं भाष्ये नास्ति। यद्यपि एतस्य सूत्रस्य चर्चा अनुदात्तगीत आत्मनेपदम् इत्यस्य प्रसंगे समागता तत्र योग विभाग विषये यस्य ज्ञानं भवद्भिः सर्वैः कृतं। कर्तरि कर्म व्यतिहारे इत्यत्र इत्यस्य सूत्रस्य कः अर्थः? अत्र घटकानि यानि पदानि तेषां कः अर्थः इतावत् विचार्यते। कर्तरि इति पदं कर्तृबोधकं सप्तम्यन्तपदम् इति अत्र लिखितं वर्तते। एवमेव अत्र व्यतिहारः विनिमयः वर्तते। तत्र यत्र अन्य संबंधनीं क्रियाम् अन्यः करोति इतर संबंधनीं च इतरः स एव कर्मव्यतिहारः। तो एवं अत्र विचारः प्रवर्तते। यत्र कर्मव्यतिहार इत्यस्य यत्र अन्य संबंधनीं क्रियां कश्चन अन्यः करोति इतर संबंधनीं च इतरः सः कर्मव्यतिहारः इति कर्मव्यतिहार पदस्य तात्पर्यं वर्तते। तद विशिष्ट क्रियावचनात् अर्थात कर्मव्यतिहार क्रियावचनात् क्रियावाचकात् धातोः क्रियावचनात् नाम क्रियावाचकात् धातोः आत्मनेपदं भवति इति सूत्रस्य अर्थः। तेन व्यतिलुनीते व्यतिपुनते अत्र लुञ् छेदने इति धातोः बहुवचने व्यतिलुनते इति
एवं विपूर्वक अतिपूर्वकात् पूय पवने धातु इति व्यतिपूनते इति रूपम अत्र दत्तं वर्तते। अत्र वि एवं अति इति उपसर्गाभ्यां सह यदा कश्चन धातुः प्रयुज्यते तत्र सह धातुः तत्र कर्मव्यतिहारे अर्थे भवति इति अनेन ज्ञायते। अतएव व्यतिलुनीते, व्यतिपुनीते, व्यतिलुनते, व्यतिपुनते इत्यादि रूपेण अत्र विचारः अत्र संजातः। अत्र भाष्य ग्रन्थः कीदृशः, कस्य विचारः भाष्ये समागतः इत्तावत् विचार्यते। अत्र प्रथमम् एव वार्तिकं वर्तते, क्रियाव्यतिहारे इति लिखितं वर्तते। क्रियाव्यतिहार इति वक्तव्यम्, क्रियाव्यतिहारे इति वक्तव्यम्। अर्थात् अत्र कर्म शब्दः न तत्र गृहीतव्यः, अपि तु क्रिया शब्दः गृहीतव्यः सूत्रे। कर्तरि कर्म व्यतिहारे इत्यस्य स्थाने कर्तरि क्रिया व्यतिहारे इति सूत्रस्य स्वरूपं स्यात्। अत्र भगवता तत्र पाणिनिना अत्र कर्म शब्दः यः प्रयुक्तः सः शोभनः नास्ति, यतोहि अत्र कर्मणः व्यतिहारः न भवति, अपि तु क्रियायाः व्यतिहारः भवति इति कृत्वा अत्र क्रिया व्यतिहारे इति सूत्रस्य स्वरूपं करणीयम् इति कात्यायनस्य मतम् अत्र वर्तते। अत्रैव क्रिया व्यतिहार इति वक्तव्यम्। अत्र विचारः विदधाति भाष्यकारः, कर्म व्यतिहारे इत्युच्यमाने इहापि प्रसज्येत देवदत्तस्य धान्यं व्यतिलुनन्ति, इह च न स्यात् व्यतिलुनते व्यतिपुनते इति। तात्पर्यं किमस्ति? यत्र कर्मणः ग्रहणं वर्तते, तो कर्मणः व्यतिहारस्य सत्वात् तत्रैव कर्तरि कर्म व्यतिहारी सूत्रस्य प्रवृत्तिः स्यात्। तेन देवदत्तस्य धान्यं व्यतिलुनन्ति इत्यत्र धान्यम् इति कर्मणः प्रयोगस्य सत्वात् अत्र देवदत्तस्य धान्यं व्यतिलुनन्ति इत्यत्रैव एतस्य सूत्रस्य प्राप्तिः स्यात्। तेन व्यतिलुनते इति रूपं स्यात्, व्यतिलुनन्ति इति रूपं न स्यात्। अपि च व्यतिलुनते व्यतिपुनते यत्र कर्मणः प्रयोगः नास्ति तत्र एतस्य सूत्रस्य प्राप्तिरेव न स्यात्। फलतः कर्तरि कर्म व्यतिहार इति सूत्रे कर्म इति पदस्य स्थाने क्रियापदं योजनीयं। कर्तरि क्रिया व्यतिहारे इत्येव सूत्रं करणीयम् इति कात्यायनस्य मतं वर्तते, यस्य विषये भगवता भाष्यकारेण व्याख्यानं विहितं वर्तते। अत्र प्रश्नः भवति यत् या दिशा दर्शिता वर्तते कात्यायनेन सा स्वीकरणीया वा अथवा न स्वीकरणीया, तत्तर्हि वक्तव्यम् इति वाक्येन सः प्रश्नः उत्थापितः भगवता भाष्यकारेणैव तस्य समाधानमपि दीयते। न वक्तव्यम्। कथं न वक्तव्यम्? अत्र तु अर्थस्यैव प्राप्तिर्न भवति, यस्य अर्थस्य कृते एतस्य सूत्रस्य अत्र विचारः वर्तते। कर्म इति पदं कथं क्रियाम् अर्थम् अत्र प्रयच्छेत्? उच्यते क्रियां हि लोके कर्म इत्युपचरन्ति, कां क्रियां करिष्यसि किं कर्म करिष्यसि। लोके कर्म शब्दः तत्र शास्त्रीय कर्म पदस्य बोधकः नास्ति, अपि तु क्रियायाः एव बोधकः भवति। यथा तत्र वाक्यं वर्तते, कां क्रियां करिष्यसि इति वाक्यं वर्तते। अत्रैव किं कर्म करिष्यसि इत्यस्य प्रयोगः भवति लोके।
अर्थात लोके कर्म शब्दः क्रियापर्यायत्वेन प्रयुज्यते। काम क्रियां करिष्यसि किं कर्म करिष्यसि उभयोः प्रयोगः भवति। यदा उभयोः प्रयोगः लोके भवति एकस्मिन्नेव अर्थे क्रियार्थे तर्हि तत्र क्रियाशब्दो वा भवेत् कर्मशब्दो वा भवेत् तस्य क्रियारूपस्य अर्थस्य लाभः तो स्वयमेव स्यात्। तर्हि तत्र क्रियापदम् एव योजनीयं कर्मपदम् इति न योजनीयम् इति यच्चिन्तनं वर्तते कात्यायनस्य तन्नोचितम् इति भगवता भाष्यकारेण अत्र विचारितम्। अथ च एवमपि कर्तव्यम्। अत्र उच्यते शास्त्रे ये शब्दाः प्रयुक्ताः ते द्विविधाः सन्ति, कृत्रिमशब्दः अकृत्रिमशब्दः। अत्र कर्मशब्दः अत्र विहितः वर्तते। कृत्रिमा कृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति नियमः। तर्हि अत्र कर्मशब्दः कृत्रिमः, क्रियाशब्दः अकृत्रिमः। तो कृत्रिमा कृत्रिमो कृत्रिमे सम्प्रत्ययः। तर्हि अत्र कृत्रिम शब्दः यः अत्र कर्म इति शब्दः गृहीतः सः कर्म संज्ञा विषये कृत्रिमः वर्तते। क्रिया शब्दः अकृत्रिमः। अतः अत्र कृत्रिमेन कर्म शब्देन अत्र कर्म शब्दस्यैव अर्थस्य ग्रहणं स्यात्, क्रियार्थस्य ग्रहणं न स्यात्। अतः अत्र क्रिया शब्दः योजनीयः इति एकः पक्षः आयाति। तस्मिन् पक्षे भगवान् भाष्यकारः कथयति क्रियापि कृत्रिमं कर्म, क्रियापि कृत्रिमं कर्म भवति। उच्यते एवं नास्ति, कर्म इत्यस्य स्वरूपं किमस्ति तत्स्वरूपं कर्तुरीस्तमं कर्म इति सूत्रं प्रकाशयति। अतएव भाष्यकारः कथयति न सिद्ध्यति कर्मद इति पदेन यस्य अर्थविशेषस्य ग्रहणं भवति, यश्चार्थः कर्तुरीस्तं कर्म इति सूत्रेण बोधितः वर्तते तस्यैव ग्रहणं स्यात्। अत्र न तु क्रिया रूपार्थस्य बोधकस्य कर्म इति पदस्य। तत्र कर्तुरीस्तं कर्म इत्युच्यते। कथं च क्रिया नाम क्रिया ईप्सितमा स्यात्। क्रिया क्रियया ईप्सिततमा न भवति, किंचित वस्तु ईप्सिततमं भवतु। अतः कर्म इति पदम अत्र क्रियाबोधकं न भवितुमर्हति। कर्तृस्तमं कर्म इति सूत्रेण प्रकृद्धात्वर्थ प्रधानीभूत व्यापार प्रयोज्य फलाश्रयत्वेन उद्देश्यं यत् वर्तते तत्कर्म कथ्यते। तादृशं कर्म अत्र नास्ति। यतोहि क्रियया क्रिया काचन इष्टमा न भवति इति अत्र जिज्ञासा या अथवा तत्र प्रश्नः भवति। तस्य समाधानं भाष्यकारः कथयति क्रियापि क्रियया ईप्सिततमा भवति। क्रियापि क्रियया ईप्सिततमा भवति। कया क्रियया? संपश्यति क्रियया, प्रार्थयति क्रियया, अध्यवस्यति क्रियया। तो संपश्यति क्रियया इत्यस्यैव उदाहरणं भाससम्मतं पश्य मृगो धावति इति यत् वर्तते, यस्य उल्लेखः वैयाकरण सिद्धांत वैयाकरण भूषण सार इति ग्रंथे, वैयाकरण भूषण इति ग्रंथे, मंजूषा ग्रंथे च समागतम् तस्मिन् विषये।
अतएव भाष्य सम्मते उदाहरणे अत्र संपश्यति क्रियायाः तत्र कर्म धावति क्रिया भवति। संपश्यति क्रियया एवं प्रार्थयति क्रियया। अत्र प्रार्थयति देवं तत्र तो देवं प्रार्थयति। कथं भूतं देवं प्रार्थयति? अत्र एतस्यापि तत्र तादृशं वाक्यं तत्र अत्र भवति। यथा अत्र देवः अथवा राजा तत्र राजा राष्ट्रं शास्ति प्रार्थयति देवदत्तः। अत्र शास्ति इति क्रिया याः शास्ति क्रिया कर्म भवति तत्र प्रार्थयति क्रिया। एवं रूपेण तत्र वाक्यानां स्वरूपं तत्र कल्पयितुं शक्यते। अत्र भाष्यकारः कथयति संपश्यति क्रियया प्रार्थयति क्रियया ध्येयस्यति क्रियया च काचन अन्या क्रिया तस्य कर्म भवति तस्याः क्रियया। स एष मनुष्यः प्रेक्षापूर्वकारी भवति। स बुद्ध्या तावत् किञ्चिदर्थं संपश्यति। संदृष्टे प्रार्थना प्रार्थिते अध्यवसाय अध्यवसाये आरम्भः आरम्भे निवृत्ति निर्वृत्तौ परावाप्ति एवं क्रियापि कृत्रिमं कर्म। तात्पर्यं किम् एतस्य? यः एषः मनुष्यः प्रेक्षापूर्वकारी भवति अर्थात् तस्य विषये सर्वं परिज्ञाय अनन्तरं तत्र वाक्यस्य प्रयोगं विदधाति। यद्यपि क्रिया या वर्तते सा न केनापि द्रष्टुं शक्या तर्हि तस्य तत्र प्रकृद्धार्थप्रधान व्यापार उद्देश्यता विषयः ये विषयः सा क्रिया कथं भवितुमर्हेत् इति वक्तुं शक्यते। तथापि अत्र भगवता भाष्यकारेण अतीव उक्तं बुद्ध्या तादृशी बुद्धिः तत्र क्रियते। तो बुद्ध्या तावत् कञ्चित् अर्थं पश्यति। यदा सः अर्थः दृष्टः तो संदृष्टे अर्थे प्रार्थना भवति। तम अर्थं तत्र लब्धुं तत्र प्रयतते। यदा प्रार्थना भवति प्रार्थिते अध्यवसायः तस्य प्राप्ति विषये तत्र क्रियान्वयनं क्रियते। यदा अध्यवसायः भवति तस्य सम्पादनाय तस्य आरम्भः क्रियते। कार्यस्य आरम्भे सति तस्य निर्वृत्तिः सिद्धिर्भवति। यदा कार्यस्य सिद्धिर्भवति तदा फलावाप्तिर्भवति। तो एवं भूताः क्रियाः तत्र जायमानाः भवन्ति। तत्र प्रथमायाः क्रिया तत् द्वितीयायाः क्रियायाः कर्म भवति। एवं क्रियापि कृत्रिमं कर्म वक्तुं शक्यते। एवं रूपेण भाष्यकारेण कृत्रिमं कर्म क्रियापि बोधिता। एवमेव अत्रापि एवमपि उभयोः कृत्रिमयोः यदा क्रियापि कृत्रिमं कर्म कर्म अपि कृत्रिमं कर्म उभयत्र कृत्रिमत्वं वर्तते। क्रियायामपि कर्मणि अपि। तर्हि कृत्रिमो कृत्रिमे कार्य संप्रत्ययः इति नियमस्य अत्र अवकाशः एव नास्ति। तर्हि कथमत्र समाधानं भवितुमर्हेत्? क्रियाशब्दो वा तत्र भवेत् नाम कर्मशब्दो वा भवेत् नाम एवं रूपेण कश्चन विचारः आयाति। तत्र भाष्यकारः कथयति यदा एवं स्थितिर्भवति एवमपि उभयोः कृत्रिमयोः क्रियापि कृत्रिमं कर्म कर्मपि कृत्रिमं कर्म तर्हि उभयगतिः प्रसज्येत।
उभयगति प्रसज्य इत्यस्य किं तात्पर्यम्? अर्थात कर्म शब्दः कर्मणः अपि बोधकः क्रियायाः अपि बोधकः भवति। कर्तरि कर्म व्यतिहारे इत्यत्र कर्म शब्दः क्रियायाः बोधकः, अन्यत्र च कर्मणः बोधकः। उभयगतिरिह भवति इति न्यायेन अत्र जायते। तस्मात् क्रिया व्यतिहार इति वक्तव्यम्। अर्थात् तत्र कर्म शब्दः क्रियाबोधकः, कर्म व्यतिहार इति शब्दस्य क्रिया व्यतिहारः इत्येव तत्र स्वरूपं भवति। किन्तु अत्र आक्षेपकर्ता कथयति यदा उभयोः उभयगति भवति तत्र फलतः अत्र कर्म शब्देन तस्य अबोधात् अत्र कथं तत्र क्रियायाः बोधकः स्यात्? अत्र कर्म शब्दः फलतः अत्र कर्म शब्दस्य ग्रहणं न करणीयं, क्रिया शब्दस्य ग्रहणं करणीयं। क्रिया व्यतिहार इति वक्तव्यं, यतो कृत्रिमा कृत्रिमयोः इति यत्य एतस्य प्रसङ्गः नास्ति। भाष्यकारः कथयति न वक्तव्यम्। इह कर्तरि व्यतिहारे इत्येता सिद्धं सोऽयम् एवं सिद्धे से यत् कर्म ग्रहणं करोति तस्य एतत् प्रयोजनं क्रिया व्यतिहारे यथा स्यात् कर्म व्यतिहारे मा भूत्। तात्पर्यं किम्? अर्थात् अत्र कर्तरि कर्म व्यतिहारे इत्यत्र कर्म शब्द ग्रहणस्य आवश्यकता एव नास्ति, केवलं कर्तरि व्यतिहारे इत्येव सूत्रं स्यात्। अत्र व्यतिहारे इत्युक्ते सति कस्य व्यतिहारः? तत्र क्रियाः आक्षेपः स्यात्, तेन क्रिया व्यतिहारः इति स्यात्। स्वयम् एवं सिद्धे सति यत् तत्र यदा क्रिया व्यतिहारः स्वयमेव अत्र भवितुम् अर्हति तर्हि कर्म ग्रहणं किमर्थम्? तर्हि कर्म शब्दः व्यर्थीभूय अत्र क्रियायाः बोधकः भवति इत्येव तात्पर्यम्। अतएव स्वयमेव सिद्धे सति यत् कर्म ग्रहणं करोति तस्य एतत् प्रयोजनं क्रिया व्यतिहारे स्यात् कर्म व्यतिहारे मा भूत्। तो क्रिया व्यतिहारे एव स्यात् कर्म व्यतिहारे न भवेत् इत्यस्य ज्ञानं कथं स्यात्? यदा कर्म शब्दः क्रियायाः बोधकः स्यात् तदैव इत्थं भवितुम् अर्हति। एवं रीत्या अत्र कर्म ग्रहणम् आवश्यकं वर्तते। कर्म पदेनैव क्रियायाः बोधकः क्रियायाः बोधः भवति। अर्थात् अत्र कर्म व्यतिहारे इति सूत्रे कर्म शब्दः क्रियापरः क्रियायाः बोधकः वर्तते। लोके तावत् कर्म पदेन क्रियायाः अपि बोधस्य दर्शनात्। एवं रीत्या अत्र कर्म व्यतिहारे इति पदे कर्म शब्दस्य किं स्वरूपम् इति तावत् भगवता भाष्यकारेण सम्यक्तया प्रतिपादितम्। अधुना कर्तरि कर्म व्यतिहारे इति सूत्रे कर्तरि इति पदस्य ग्रहणस्य का आवश्यकता इति विषये विचारः भवति। अथ कर्तृग्रहणं किमर्थम्? तात्पर्यम् इत्थमस्ति यत्र कर्तरि कर्म व्यतिहारे इत्यत्र कर्म ग्रहण विषये विचारः सञ्जातः। तस्य विचारस्य आशयः वर्तते अत्र कर्म शब्दः क्रियायाः एव बोधकः वर्तते। लोके कर्मपदेन क्रियायाः ग्रहणस्य सत्त्वात् फलतः अत्र न कश्चन दोषः। कृत्रिमे कार्यसम्प्रत्ययः इति रीत्या कर्मपदेन क्रियायाः बोधः न भवेत् इति कृत्वा क्रियापदस्य ग्रहणम् अत्र करणीयम् इत्यस्यापि खण्डनं भगवता भाष्यकारेण कृतं। यत् क्रियापि कर्म भवति क्रियायाः, अतएव तत्र उक्तं वर्तते यथा भवद्भिः सर्वैः क्रियापि क्रिया नाम क्रियया ईशितम् स्यात् एवं रूपेण अत्र प्रतिपादनं विहितम्। अधुना कर्तृग्रहण विषये विचारः भवति। अत्र वार्तिककारः कथयति कर्म व्यतिहारादिषु कर्तृग्रहणं भाव कर्म निवृत्त्यर्थम्। अर्थात कर्म व्यतिहारादिषु अत्र आदि इति पदस्य ग्रहणं कृतं। तो आदिग्रहणेन शेषात् कर्तरि परस्मैपदम् इत्यतः प्राक् अनुवृत्तौ अपि फलाभाव प्रतिपादनार्थम् अत्र आदिपदस्य ग्रहणं कर्तुं वर्तते। फलतः कर्मव्यतिहारादिषु कर्तृग्रहणं यत् वर्तते तत्
भाव कर्म निवृत्त्यर्थ अर्थात यदा भावे लकारः कर्मणि लकारः वर्तते तत्र परस्मैपदं न भवतु तत्र आत्मपदमेव भवति एवं रूपेण तत्र भावे कर्मणि आत्मपदस्य नियमनाय एतद् वर्तते कर्मव्यतिहारे कर्तृग्रहणं क्रियते भावकर्मणोः अनेन आत्मपदं वाप्नोति अनेन कर्तृकव्यविहते इति सूत्रेण भावकर्मणो आत्मनेपदं स्यात् कर्तरि एव परस्मैपदम् आत्मनेपदं स्यात् इत्यर्थः इतरथा हि तत्र प्रतिषेधे भावकर्मणोः प्रतिषेधः इतरथा नाम यदा भावकर्मणो तत्र कर्तृग्रहणं न क्रियते भाक्रियमाणे कर्तृग्रहणे भावकर्मणोः अपि आत्मनेपदम् अनेन प्रसज्यते यदा तत्र कर्तृग्रहणम् अत्र न क्रियते तो भावकर्मणोरपि यथा कर्तरि आत्मनेपदं भवति कर्तरि कर्मव्यतिहारि सूत्रेण तथैव भावकर्मणोः अपि आत्मनेपदविधानम् अनेनैव सूत्रेण स्यात् भावकर्मणो हि सूत्रं तत्र व्यर्थं स्यात् तत्र को दोषः तत्र प्रतिषेधे भावकर्मणो प्रतिषेधः दोषः कः स्यात् अर्थात् तत्र प्रतिषेधे भावकर्मणो प्रतिषेधः स्यात् भावे कर्मणि च तत्र अनेनैव सूत्रेण स्यात् तत्र तस्य भावकर्मणो इति सूत्रस्य इदं सूत्रं बाधकं स्यात् तत्र प्रतिषेधे भावकर्मणोरपि आत्मनेपदस्य प्रतिषेधः प्रसज्येत अर्थात यत्र कर्मव्यतिहारे भावे कर्मणि च लकारः तत्रापि अनेनैव सूत्रेण कर्तृकर्मव्यतिहारि सूत्रेणैव तत्र आत्मनेपदस्य नियमनं स्यात् भावकर्मणि सूत्रस्य नियमनं केवलं भावे तत्र सामान्येन यत्र भावे लकारः सामान्येत कर्मणि लकारः तत्तु भावकर्मणि इत्यनेन आत्मनेपदं स्यात् किन्तु यत्र भावे कर्मव्यतिहारे भावे लकारः कर्मव्यतिहारे कर्मणि लकारः तत्रापि अनेनैव सूत्रेण स्यात् इति तात्पर्यम् यदा कर्तरि इति क्रियते तदा कर्तरि यदा लकारः तदैव कर्मव्यतिहारे विषये एतत् सूत्रस्य प्रवृत्तिर्भवति अन्यत्र न भवति इति अनेन ज्ञायते अतएव अत्र प्रतिषेधे भावकर्मणोरपि अनेन आत्मनेपदस्य प्रतिषेधः प्रसज्येत् व्यतिगम्यन्ते ग्रामाः व्यतिहन्यन्ते दस्यवः तदा उच्यते अयं दोषः न भवितुमर्हति कथं न वा अनन्तरस्य प्रतिषेधः अनन्तरस्य प्रतिषेधः न वा एष दोषः किं कारणम् अनन्तरस्य प्रतिषेधः अनन्तरस्य पठितस्य प्रतिषेधः अनन्तरं यद् आत्मनेपदविधानं तस्य प्रतिषेधः कुत एतत् अनन्तरस्य विधिर्भाव प्रतिषेधो वा भवति पूर्वा प्राप्तिः प्रतिषिधा तया भविष्यति तात्पर्यम् इत्थमस्ति अत्र कर्तरिकर्मव्यतिहारे यत् यत् सूत्रं वर्तते तत् सूत्रम् अनन्तरस्य प्रतिषेधकं स्यात् व्यवहितस्य प्रतिषेधकं न भवति तो अनन्तरं यत् आत्मनेपदविधानं तस्य प्रतिषेधः तर्हि आत्मनेपदस्य मुख्यविधायकं शास्त्रं किमस्ति अनुदात्तगीत आत्मनेपदम् अत्र अतः कर्मव्यतिहारे कर्तरिकर्मव्यतिहारे यत् सूत्रं वर्तते अनुदात्तगीत आत्मनेपदं यत् सूत्रं वर्तते तयोर्मध्ये भावकर्मणो इति सूत्रं वर्तते अतः अत्र अनन्तरं यदात्मनेपदविधानं तस्य तस्यैव प्रतिषेधकं स्यात् कुत एतत् अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा पूर्वा प्राप्तिः प्रतिषिद्धा पूर्वा प्राप्तिः अप्रतिषिद्धा भवति तो तया भविष्यति अर्थात तेन अत्र कार्यं भविष्यति तो ननु चेयं प्राप्तिः पूर्वा प्राप्तिं बाधते अर्थात तत्र कर्तरिकर्मव्यतिहारि सूत्रं पूर्वां प्राप्तिं तत्र बाधेत तदा उच्यते नोत्सहते प्रतिषिद्धा सती बाधितुं यदा एतस्याः प्रतिषेधः स्यात् फलतः तत्र तेन बाधकत्वं न भवितुमर्हति उत्तरार्थं तर्हि चेत् अत्र कश्चन
कल्पः वर्तते, तस्य दोषः वर्तते, तर्हि अत्र यत् कर्तृग्रहणं वर्तते तत् कर्तृग्रहणं तत्र उत्तरसूत्रेषु अनुवृत्त्यर्थं तत्र कर्तृग्रहणं क्रियते। तदा उच्यते उत्तरसूत्रे कस्मिन् उत्तरसूत्रे तत्र कर्तृग्रहणम् आवश्यकं भवति। यतोहि अनन्तरं तत्र सूत्रं वर्तते शेषात् कर्तरि प्रश्नपदम् इति सूत्रं। तत्र तु कर्तरि इति पदम् अस्त्येव। तर्हि कथं तत्र उत्तरसूत्रे कर्तृग्रहणं कर्तव्यम् उच्यते? उत्तरार्थं तर्हि कर्तृग्रहणं कर्तव्यं न कर्तव्यं, क्रियते तत्रैव शेषात् कर्तरि प्रश्नपदम् इति। अत्र शेषात् कर्तरि प्रश्नपदम् इति सूत्रे कर्तरिग्रहणम् अस्त्येव। तदा उच्यते द्वितीयं कर्तृग्रहणं कर्तव्यम्। अर्थात् अत्र यत् एकं शेषात् इति पदं वर्तते, कर्तरि इति पदं वर्तते, अनन्तरमपि कर्तरि इति पदस्य अनुवृत्तिः करणीया। किमर्थं करणीया? उच्यते किं प्रयोजनं? कर्तैव यः कर्ता तत्र यथा स्यात् यत्र कर्तरि एव लकारः वर्तते तत्र अन्यत्र लकारः नास्ति, तत्रैव परस्मैपदं भवति। यत्र कर्तरि कर्तरि अर्थेपि वर्तते, कर्मणि अर्थेपि वर्तते, तदा केवलं तदा कर्तारूपः कर्ता अत्र नास्ति। कर्तृरूपः अपि अर्थः वर्तते, कर्मरूपः अपि अर्थः वर्तते। तत्र एतस्य सूत्रस्य कर्म कर्तरि विषये प्राप्तिरेव न भवति। तत्र कारणं किमस्ति? द्वितीयस्य कर्तरि इति पदस्य शेषात् कर्तरि प्रसृत सूत्रे अनुवर्तनस्य सत्त्वात्। एवं एतत् प्रयोजनम् एतस्य वर्तते। अतएव अयं प्रसंगः पूर्वस्मिन् सूत्रेपि समागतः। अनुदात्ततात्म्यपदम् इति सूत्रविषये। अतएव तत्रापि भाष्यकारेण एवं विचारः कृतः वर्तते। एवं कर्तृकविषये इत्यत्र कर्तृग्रहणं प्रत्याख्यायते, तत्प्रोक्तम् उत्तरत्र अनुवर्तते शेषात् कर्तरि कर्तरि इति। एवं तत्रापि समाहितम् तत्र अनैव रीत्या। इत्थम् अत्र कर्तरकर्म व्यतिहारे इति सूत्रे अत्र क्रियाशब्दस्य प्रयोगः कथं कृतः इति विचारः सञ्जातः। एवं अत्र कर्तृग्रहणस्य का आवश्यकता इति विषयोऽपि अत्र विचारितः। तत्र कर्तरिकर्म व्यतिहारे इति सूत्रे कर्तरिग्रहणस्य यद्यपि आवश्यकता नास्ति, तथापि यत्र कर्तरि इति पदं यत् प्रयुक्तं वर्तते तस्य अयमेव आशयः यत् कर्तरि इति पदं यत् वर्तते सूत्रे तस्य उत्तरत्र सूत्रे अर्थात् शेषात् कर्तरि प्रश्नपदम् इति सूत्रे अनुवर्तनं भवति। तत्र यः कर्ता एव केवलं वर्तते अर्थः, कश्चन अन्यः अर्थः तस्य लकारस्य नास्ति, तत्रैव शेषात् कर्तरि परस्मैपदे सूत्रस्य प्रवृत्तिर्भवति। तेन परस्मैपदस्य नियमनं क्रियते। यत्र च कर्तापि अर्थः वर्तते, कर्मापि अर्थः वर्तते, तत्र शेषात् कर्तरि परस्मैपदम् इति सूत्रस्य तत्र प्रवृत्तिर्न भवति। फलतः तत् कर्मत्कर्मणातुल्यक्रिया इति सूत्रेण अत्र कर्मवद्भावसत्त्वात् तत्र कर्मणि लकारः भवति। एवं भूयान् विचारः अतीव सूक्ष्मः विचारः भगवता भाष्यकारेण अत्र विहितः। अग्रे सूत्रं वर्तते न गतिहिंसार्थेभ्यश्च न गतिहिंसार्थेभ्यश्च इति सूत्रं यत् वर्तते एतस्य किं तात्पर्यम्? एतस्मिन् विषये उच्यते यत् एतत् सूत्रम् अत्र गत्यर्थकः यः धातु, हिंसार्थकः यः धातु, तत्र कर्मव्यतिहारे अर्थे तत्र आत्मने पदं न भवति। अर्थात् गत्यर्थकात् हिंसार्थकात् धातोः कर्मव्यतिहारे आत्मने पदं न भवति इति सूत्रार्थः।
अत्र कर्तरिकर्मविचारे सूत्रेण आत्मनेपदस्य प्राप्तिर्भवति तस्य प्रतिषेधं विदधाति इदं सूत्रं न गतिहिंसार्थेभ्यः गत्यर्थेभ्यः हिंसार्थेभ्यः धातुभ्यः कर्मव्यतिहारे आत्मनेपदं न भवति इति एतत् सूत्रस्य तात्पर्यं व्यतिगच्छन्ति व्यतिसर्पन्ति व्यतिहिंसन्ति व्यतिघ्नन्ति इत्यादिकानि एतस्य सूत्रस्य तत्र प्रयोजनानि सन्ति। अत्र एकं वार्तिकं वर्तते प्रतिषेधे हसादीनाम् उपसंख्या अत्र न गतिहिंसार्थेभ्यः इति सूत्रं यद् वर्तते तत्र हसादीनामपि ग्रहणं कर्तव्यम् अर्थात् न हिंसार्थक हसादीनां हसादिभ्यश्च या न गतिहिंसा हसादिभ्यश्च इत्यादि रूपेण तत्र ग्रहणं करणीयम्। प्रतिषेधे हसादीनाम् उपसंख्यानं कर्तव्यं व्यतिहसन्ति व्यतिजल्पन्ति व्यतिपठन्ति एवं रूपेण एतेषां धातूनां विषयेपि तत्र आत्मनेपदस्य निषेधः करणीयः इति भाष्यकारः अत्र एवं वार्तिककारस्य एवं रूपेण अत्र व्याख्यानं विदधाति। अपि च हरिवह्योरप्रतिषेधः किन्तु अत्र गत्यर्थकधातुषु ह्री धातोः वह धातोः प्रतिषेधः न भवति अर्थात् कर्मव्यतिहारे अत्र ह्री धातोः वह धातोः यदा आत्मनेपदस्य नियमनं भवति तत्र आत्मनेपदस्य नियमनस्य प्रतिषेधः प्राप्नोति तत्र उच्यते अप्रतिषेधः अनयोः प्रतिषेधः न भवति हरिवह्योः अप्रतिषेधः भवति इति वक्तव्यं। संप्रहरन्ते राजानः संविवहन्ते गर्गैः एवं रूपेण अत्र दृष्टं। भाष्यकारः कथयति ह्री धातु इति विषये तु वक्तुं शक्यते किन्तु वह धातुः गत्यर्थः इति न वक्तुं शक्यते स न बहिः गत्यर्थः वह धातु गत्यर्थे नास्ति। कथं नास्ति देशान्तर प्रापण क्रिया अत्र बहिः अर्थात् साक्षात् धातोः गत्यर्थः न प्रतीयते अपितु तत्र फलितार्थः गत्यर्थः वर्तते। देशान्तर प्रापण क्रिया अत्र बहिः इत्यस्य किं तात्पर्यं देशान्तर प्रापण क्रिया यथा भारं वहति अत्र देशान्तर प्राप्त्युसर्जनं प्रापणम् अस्य वाच्यं भवति तत्र तु गतिः अत्र नान्तरीयकत्वात् प्रतीयते यावत् गमनं न कुर्यात् तावत् देशान् प्राप्तिः न भवितुमर्हेत् इति तत्र नान्तरीयकतया तस्य प्रतीतिः भवति। गत्यर्थस्य वस्तुतः धातुः या वर्तते स केवलं प्रापणे एव वर्तते। अत्र अस्यैव न्यायसिद्धार्थस्यैव अनुवादकम् अत्र अर्थग्रहणं कृतं वर्तते न गतिहिंसार्थेभ्यः। गर्गाणां तु प्रापणं कन्याद्वारकं वर्तते एवं वहेः गत्यर्थत्वाभावः इत्यरूपेण कयुतो प्रतिपादितवान्। इत्थं न गहन्ति गतिहिंसार्थेभ्यः इत्यस्यापि सूत्रस्य व्याख्यानम् अत्र संजायते। अग्रे तत्र इतरातरन्योन्यो पदाच्च इति सूत्रस्य व्याख्यानं वर्तते। एतत् सूत्रस्य किं स्वरूपं कश्चार्थः इति तावत् उच्यते। अत्र एतत् सूत्रस्य अर्थः वर्तते यत्र इतरेतरः अन्योन्यः इत्येवं तत्र उपपदं भवति तर्हि तस्मात् उपपदात् धातोः कर्मव्यतिहारे आत्मनेपदं न भवति। यथा इतरेतरस्य व्यतिलुनन्ति अन्योन्यस्य व्यतिलुनन्ति इत्यादि स्थलेषु अत्रापि आत्मनेपदस्य निषेधः भवति। तो परस्परोपपदाच्चेति वक्तव्यम्। अत्र वार्तिककारः कथयति यथा इतरेतर इति शब्दः अन्योन्य इति शब्दः तथैव परस्पर इति शब्दः अर्थात् इतरेतर अन्योन्य परस्पर एतेभ्यः उपपदेभ्यः तत्र
धातुभ्यः किं भवति कर्म इतिहारे विषये आत्मनेपदस्य नियमनं न भवति। तेन परस्परस्य व्यतिलुनन्ति परस्परस्य व्यतिपुनन्ति इतरेतरस्य व्यतिलुनन्ति इतरेतरस्य व्यतिपुनन्ति अन्योन्यस्य व्यतिलुनन्ति अन्योन्यस्य व्यतिपुनन्ति एवं रूपेण सर्वत्र अत्र कार्यस्य आत्मनेपद विधानस्य अत्र प्रतिषेधानेन भवति। फलतः शेषात् कर्तरि प्रसृतम् इति सूत्रेण अत्र परस्मैपदस्य नियमः जायते इत्येवमुक्ता अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।